హలో హాయ్ ఎవ్రీవన్ అండి. మారుతి సాహితీ ఛానల్ ప్రేక్షకులకు స్వాగతం సుస్వాగతం అండి. అంతా బాగున్నారండి? మేమంతా బాగున్నామండి. ఈరోజు శివరాత్రి మహాపర్వదిన సందర్భంగా స్వామివారికి సంబంధించి శివ సహస్రనామ స్తోత్రం మన మారుతి సాహితీ ఛానల్లో ఉందామండి. స్వామివారి ఆశీస్సులు, అమ్మవారి ఆశీస్సులు మనందరికీ ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ శ్రీ శివ సహస్రనామ స్తోత్రం. శ్రీ శివ సహస్రనామ స్తోత్రం పూర్వపీఠిక. वासुदेव उवाच ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम सङ्ग्रहमादितः उपमन्युरुवाच ब्रह्म प्रोक्तैरुषिर्प्रोक्तैर्वेदवेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महर्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यदोक्तैः साधु यथोक्तैः साधुभिः ख्यातैर्मुभिनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभं श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यस्तत्परमं ब्रह्म प्रोक्तं सनातनं वक्षे यदुकुलश्रेष्ठ शृणुस्वाविहितो मम वरैनं भवं देवं भक्तस्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं न शक्यं विस्तरात् कृष्णं वक्तुं सर्वस्य केनचित् युक्तेनामपि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते कास्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्येन माधवा किन्तु देवस्य महतः संक्षिप्तार्धपदाक्षरं शक्तितच्चरितं वक्षे प्रसादात् तस्य धीमतः अप्राप्यतु ततोऽनुज्ञां न शक्य स्तोतुमीश्वरः यदा तेनाभ्यानुज्ञातः स्तुतो वै सदा तथा मया अनादिनिधनस्याहं जगज्योनेर्महात्मनः नाम्नां किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना दशनामसहस्राणि यन्याः प्रपितामहा तानि निर्मध्य मनसा दध्नो घृतमिवोद्धृतं गिरेः सारं यथा हेमपुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तदैतत्सारमुद्धृतं सर्वपापहमिदं चतुर्वेदसमन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्यं पावनं महत् इदं भक्ताय दातव्यं श्रद्धदानास्तिकाय च नाश्रद्धदानरूपाय नास्तिकाय जितात्मने यश्चाभ्यसूयते देवं कारणात्मनमीश्वरं स कृष्णनरकं याति सः पूर्वैः सह आत्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमं यं ज्ञात्वा अन्तकालेऽपि गच्छेत परमां गतिं पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् यदा प्रभृति चैवाय ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः
ब्रह्मलोकादायं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डे पुरा प्रापात् तेन तण्डीकृतो भाभवत् स्वर्गाच्चैवात्र भूर्लोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो स्तवनामुत्तमं स्तवं ब्रह्मणामपि यद्ब्रह्मा वराणामपि यत्परं तेजसामपि यत्तेजस्तपासामपि यत्तपः शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धी देवानामपि यो देवा ऋषीणामपि यस्वसृषि यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभवतामपि योगीनामपि यो योगी कारणाञ्च कारणं यतो लोकां सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मा भूतस्य हरस्यामि तेजसा अष्टोत्तरसहस्रं तु नाम्ना शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कमाना व्यपि श्रीशिवसहस्रनामस्तोत्रं ध्यानं शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभेदं दक्षभागैवन्तं नागं पाशं च घण्टां प्रलयहुतवहं चाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि ॐ स्थिरहस्तानो प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरणाक्षश्च सर्वभूतहरप्रभु प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् कचरो गोचरार्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालान्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रञ्च महाञ्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयं भूता आदिरादिकरो निधिः सहस्राक्षो विशालाक्षो सोमो नक्षत्रसाधकः चन्द्रः सूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः अत्रिरत्र्या नमस्कर्ता मृगबाणार्पणानगः महातपा घोरतपादीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेताः सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापति विश्वरूप स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वासा काम एव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलुदरो धन्वी बाणहस्तकपालवान् अशनीशतग्निखड्गी पट्टीशी चायरी महन् स्रुवहस्तः सुरूपश्च तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतीर्थ कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गन्धधारी कपर्जपिः ऊर्ध्वरेता ऊर्ध्वलिङ्गा ऊर्ध्वशायी नवत्सलः त्रिजटी चीरवासाच्च
रुद्रः सेनापतिर्विभुः अहच्चरो नक्तञ्चरस्तिग्मन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च अर्धचर्माम्बरावृतः कालयोगी महानादः सर्वकामा चतुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नृत्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पाशो नित्यो गिरिरुहासनभः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अदर्शनो दर्शनात्मा यज्ञः कामनाशकः दक्षयज्ञापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोऽर्धोऽजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षः कर्णस्थितिर्विभुः सुतीक्ष्णधनुश्चैव महाकायो महासनः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्व सहाया कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशना सहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धि सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजोगो मूर्तगोबली वेणवी पणवी ताली खली काला कटंकट नक्षत्र विग्रह मतिर्गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेढ्रजो बलचारी च महीचारी श्रुतस्तदा सर्वतूर्यनिनादी च सर्वातोद्यपरिग्रह व्यालरूपो गुहावासी गुहोमाली तरङ्गवित् त्रिदशत्रिकालदृक्कर्म सर्वबन्धविमोचनः बन्धनस्व सुरेन्द्राणां यधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधुनिषेवितः प्रस्कन्धनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासा सर्वचारी दुर्वासा वासवो अमरः हैमो हेमकरो यज्ञः सर्वधारी धीरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहकर्ता सर्पचीरनिवासनः मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपधृत् सर्वकामवरश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपाती ह्यवशक्कगः रौद्ररूपांशुरादित्यो बहुरश्मी सुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षिरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो हर्षवर्धार्धकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्धा सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणामृद्रव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी च मुस्तम्भन एव च वृत्तावृत्तकरस्थालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तञ्च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मपितामहः चतुर्मुखो महालिङ्गच्चारुलिङ्ग सदैव च लिङ्गाध्यक्षसुराध्यक्षो योगाध्यक्षयुगावः बीजाध्यक्षो बीजकर्ता आद्यात्मानुगतो बलः इतिहासः सकल्पश्च गौतमोऽथ निशाकरः
दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरक्कलिः लोककर्ता पशुपतिर्महाकर्ता हनौषधः अक्षरं परमं ब्रह्म बलवच्चक्र एव च नीतिर्ह्यनीतिशुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नादर्पणात् त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकर अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यवर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निर्वग्रः स्वस्तिदा स्वस्ति भावच्च भागी भागकरो लघुः उत्सङ्गच्च महङ्गच्च महागर्भपरायणः कृष्णवर्णः सुवर्णच्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायश महामूर्धा महामात्रो महानेत्रो निशालयं महान्तको महाकर्णो महोष्णश्च महामहोष्टच्च महाहनुः महानासो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महारस्को ह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्टच्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नच्च प्रसादच्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुने वृक्षकारो वृक्षकेतनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशीर्षसामान्या रुक्ससहस्रामिति ते क्षणः सहस्रामिते क्षणः यजुःपादभुजो गुह्यप्रकाशो जङ्गमस्तथा अमोघार्धप्रसादच्च अभिगम्य सुदर्शन उपकारप्रियः सर्वकनककाञ्चनच्च विः नाभिर्नन्दिकरो भावः पुष्करस्तपतिस्थिरः द्वादशस्त्रानश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालच्च मकरकालपूजितः सगणो गुणाकरश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुणोर्गुणः लोकपालस्तदा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थक्रियावस्तो विश्वकर्ममतिर्वरः विशालशाकस्थो माष्ट्रो ह्यम्बुजालसुनिच्चलः कपिलः कपिशः शुक्ल आयुश्चैव महावरोवरः गन्धर्वो ह्यदितिस्कार्ष्य सुविज्ञेय सुशारदा परश्वधायुधो देवो ह्यनुकारी सुबान्धवः तुम्भवीनो महाक्रोधः ऊर्ध्वारेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलोनलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः सयज्ञारी सकामारिर्महाद्रष्टो महायुधः बहुधा निन्दितः सर्वः शङ्करादनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुज्ञानिलाभश्च चेकितानो हविस्तदा अजैकपाच्च कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतु स्कन्दो वैश्रवणस्तदा धाता शक्रश्च विष्णुश्च मित्रस्वष्टा ध्रुवोदरः प्रभावः सर्वगो वायुरर्यमा प्रभावः सर्वगो वायुरर्यमारसवितारभिः उषङ्गच्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावः पद्मानाभो महागर्भचन्द्रभक्तो अनिलोनलः बलवाश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवादेवः सुखासक्तः सदसत्वरत्नवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्चदः सारग्रीवो महाजत्रुలలో
सारग्रीवो महाजत्रुरलोलच्च महौषधः सिद्धार्धकारी सिद्धार्धचन्दो व्याकरणोत्तरः सिंहनाद सिंहदष्ट्रा सिंहगा सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोहितस्तरः सारंगो नवचक्रांगा केतुमाली सभावनः भूतालयो भूतपति होरात्रमनिन्दितः वाहिता सर्वभूतानां निलयच्च विभुर्भवः अमोघः संयतो ह्यश्वो भोजनप्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपाली गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तदा गुहापाला प्रवेशना प्रकृष्टारिष्मः हर्षो जितकामो जितेन्द्रिय गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतु महादातुनैकसानुर्चरः आवेदनीय आदेशः सर्वगन्धसुकावः तोरणस्तारणो वातः परधीपतिकेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणादिकः नित्य आत्मसहायच्च देवासुरपतिपतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवाधहरणो हरिः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्चरदयोगी च सर्वयोगी महाबलः समाम्नायास्तीर्थदेवो महारथः निर्जीवो जीवनो यन्त्र शुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्तांगो महार्णवनिपानवित् मूलं विशालो ह्यमृतो अव्यक्तस्तपोनिधि आरोहणाधिरोहच्च शीलधारी महायशा सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानादहनो वदः न्यायनिर्वापणपाद पण्डितो ह्यचलोपमः बहुमालो महामाला शशिहरसुलोचनः विस्तारो लवणकूपस्त्रियुगसफलोदयः त्रिलोचना विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शर सर्वायुधः सह निवेदनः सुखा जातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्थालः करस्थाली ऊर्ध्वसंवहनो महन् छत्रं सुच्छत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षककुपो वज्रीशतजिह्वसहस्रपात् सहस्रमूर्धा देवेन्द्र सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्ग शरण्या सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठ कृष्णपिङ्गलः ब्रह्मदण्डा विनिर्माता शतग्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मे ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मजेता स्वयंभुवः ऊर्ध्वगात्मा पशुपतिर्वितारात्मा मनोजवः चंदनी पद्मनालाग्रह सुरभ्युत्तरणो नरः कर्णिकार महास्रग्वी नीलमौली पिनाकधृत् उमापति उमाकान्तो जह्नवी धृतुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्रश्रो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गो वृषेश्वरः साध्यर्षिर्वासुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गसु संक्षेप्तो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाक्षणः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्युसि निर्गमः सदस्सद्व्यव्यमनोरथः
వ్యక్తం అవ్యక్తం పితామాతా పితామహ స్వర్గద్వారం ప్రజాద్వారం మోక్షద్వారం త్రివిష్టపం నిర్వాణం సాధనశ్చైవ బ్రహ్మలోకపరాగతి దేవాసుర వినిర్మాత దేవాసురపరాయణః దేవాసుర గురుర్దేవో దేవాసుర నమస్కృతః దేవాసుర మహామాత్రో దేవాసుర గణాశ్రయః దేవాసుర గణాధ్యక్షో దేవాసుర గణాగ్రణి దేవాతిదేవో దేవర్షి వాసుదేవాసుర వరప్రదః దేవాసురేశ్వరో విశ్వో దేవాసుర మహేశ్వరః సర్వదేవమయాచింత్యో దేవతాత్మా సంభవః ఉద్విత్విక్రమో వైద్యో విరజో నీరజో అమరః ఈడ్యో హస్తీశ్వరో వ్యాఘ్రో దేవసింహో నరషభః విబుధో ఆగ్రవరః సూక్ష్మ సర్వదేవస్తపోమయః సుయక్తః శోభనో వజ్రీ ప్రాసానాం ప్రభావ్యయః గుహాకాంతో నిజస్సర్గః పవిత్రం సర్వపావనః శృంగే శృంగప్రియో బభ్రూ రాజరాజో నిరామయః అభిరామः సురగణో విరామः సర్వసాధనः లలాటాక్షో విశ్వదేవో హరిణో బ్రహ్మవర్చసः స్థావరాణాం పతిశ్చైవ నియమేంద్రియవర్ధనः సిద్ధార్థా సిద్ధభూతార్థ్యో అచింత్యో సత్యవ్రతః శుచిః వ్రతాదిపః పరం బ్రహ్మ భక్తానాం పరమాగతిః ముముక్తో ముక్తతేజాస్తా శ్రీమాన్ శ్రీవర్ధనో జగత్. శ్రీ శివ సహస్రనామ స్తోత్రం ఉత్తరపీఠికా ఫలశ్రుతి. యథా ప్రదానం భగవానితి భక్త్యా స్తుతో మయా యం న బ్రహ్మాదయో దేవా విద్యుస్తత్వేన ఋషయః స్తోత్రవ్యర్చ వంద్యం చ స్తోత్ర జగత్పతిం భక్త్యా త్వేవం పురస్కృత్యం మయా యజ్ఞపతిర్విభుః తతోऽభ్యనుజ్ఞానం సంప్రాప్త్యం స్తుతో మతిమతాం వర. శివమేభిస్తువం దేవం నామభిః పుష్టివర్ధనే నిత్యయుక్తః శుచిర్భక్తః ప్రాప్త్యోత్యాత్మానాత్మనా ఏతద్ధి పరమం బ్రహ్మాదిగచ్చతి. ఋషియశ్చైవ దేవాశ్చ స్తువంత్యేన తత్పరం స్తూయమానో మహాదేవస్తుష్యతే నియతాత్మభిః భక్తానుకంపీ భగవానాత్మసంస్థాకరో విభుః. తదైవ చ మనుష్యే చే మనుష్యా ప్రధానతః ఆస్తికాః శ్రద్ధదానాచ్చ బహుభిర్జనన్మభిస్తవై భక్త్యా హన్యన్యమీశానాం పరం దేవం సనాతనం కర్మణా మనసా వాచా భావేన మిత తేజసా శయానా జాగ్రమాణాచ్చ వ్రజన్నుప సంష్టదా ఉన్మిషన్నిమిషైశ్చైవ చింతయంతః పునః పునః శృణుత్వం శ్రావయంతశ్చ కథం యత్తతే భవం స్తువంతః స్తూయమానాచ్చ తుష్యంతి చ రమంతి చ జన్మకోటి సహస్రేషు నానా సంసారయోనిషు జంతోర్విగత పాపస్య భవేద్భక్తి ప్రజాయతే ఉత్పన్నా చ భవేద్భక్తి అనన్యా సర్వభావతః భావినః కారణే చాస్య సర్వయుక్తస్య సర్వదా ఏతద్దేవేషు దుష్ప్రాపం మనుష్యేషు న లభ్యతే నిర్విఘ్నా నిశ్చలా రుద్రే భక్తిరవ్యభిచారిణే తస్యేవ చ ప్రసాదేన భక్తిరుత్పద్యతే వృణాం येन यान्ति परां सिद्धिं तद्भागवत चेतसा ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरं प्रपन्नवत्सलो देवः संसारात् तान् समुद्धरेत् एवमन्ये विकुर्वन्ति देवाः संसारमोचनं मनुष्याणां मृते देवं नान्या शक्ति स्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासा स्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्म स्वयमाधरयत् गीयते च सबुध्येत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एतत्पठन्ते या एकभक्त्या तु शङ्करं या गतिः साङ्ख्ययोगानां व्रजन्त्येतां गतिं तथा
स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्धमेकं चतुर्भक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितं ब्रह्म प्रोवाच शक्राय शक्र प्रोवाच मृत्युस्वे मृत्यु प्रोवाच रुद्रेभ्यस्तण्डिमागतं महता तपसा प्राप्य स्तण्डिना ब्रह्म सद्मने तण्डि प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधवः नारायणाय साध्याय समादिष्टाय धीमते यया यमाय प्राह भगवान् साध्यो नारायणाच्युतः नाचिकेताय भगवानः वैवस्वतो यमः मार्कण्डेय वार्ष्णेयाय नाचिकेतोऽभ्यभाषतः मार्कण्डेयान्मया प्रोक्तं नियमेन जनार्दन तवाप्यहमित्रघ्नस्तवं दद्यां ह्यविश्रुतं स्वर्गमायुरारोग्यमायुष्यं धन्यं वेदेन संमितं नास्य विघ्नं विकुर्वन्ति दानवायक्षराक्षसा पिशाचाया तु दानवा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षन्तो अश्वमेधफलं लभेत् इति श्री महाभारते अनुशासनपर्वणे महादेवसहस्रनामस्तोत्रं नाम 17వ అధ్యాయः సంపన్నం. శివయ్య తండ్రి ఆశీస్సులు, పార్వతమ్మ తల్లి ఆశీస్సులు మనందరికీ ఎల్లవెల్లలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మహాశివరాత్రి పర్వదిన శుభాకాంక్షలు మీ అందరికీ మరోసారి మనస్ఫూర్తిగా తెలియజేసుకుంటూ మనందరం స్వామివారి అమ్మవారి కరుణా కటాక్ష వీక్షణాలకు ఎల్లెప్పుడు మనమందరం పాత్రులం కావాలని మనస్ఫూర్తిగా కోరుకుంటూ ఉంటానండి. మీ మారుతి సాహిత్య ఛానల్.